भगवते वासुदेवाय। श्रीशुक उवाच इत्युदीरितमाकर्ण्य देवर्षेरुद्धवो ब्रवीत् सभ्यानां मतमाज्ञाय कृष्णस्य च महामतिः। उद्धव उवाच यदुक्तमृषिणा देव साचव्यं यक्ष्यतस्त्वया कार्यं पैतृष्वसेयस्य रक्षा च शरणैषिणा यष्टव्यं राजसूयेन दिक्चक्रजयिना विभो अतो जरासुतजय उभयार्थो मतो मम अस्माकञ्च महानर्थो ह्येतेनैव भविष्यति यशश्च तव गोविन्दराज्ञो बद्धान् विमुञ्चतः स वै दुर्विषहो राजा नागायुतसमो बले बलिनामपि चान्येषां भीमं समबलं विना द्वैरथे स तु जेतव्यो माशताक्षौहिणीयुतः ब्रह्मण्योऽभ्यर्थितो विप्रैर्न प्रत्याख्यातिकर्हिचित् ब्रह्मवेषधरो गत्वा तं भिक्षेत वृकोदरः हनिष्यति न सन्देहो द्वैरथे तव सन्निधौ निमित्तं परमीशस्य विश्वसर्गनिरोधयोः हिरण्यगर्भः सर्वश्च कालस्यारूपिणस्तव गायन्ति ते विशदकर्मगृहेषु देव्यो राज्ञां स्वशत्रुवधमात्मविमोक्षणञ्च गोप्यश्च कुञ्जरपतेर्जनकात्मजायाः पित्रोश्च लब्धशरणामुनयो वयञ्च जरासन्धवधः कृष्णभूर्यर्थायोपकल्पते प्रायः पाकविपाकेन तव चाभिमतः क्रतुः। श्रीशुक उवाच इत्युद्धववचो राजन् सर्वतो भद्रमच्युतम् देवर्षिर्यदुवृद्धाश्च कृष्णश्च प्रत्यपूजयन् अथादिशत्प्रजानाय भगवान् देवकीसुतः भृत्यान् दारुकजैत्रादीननुज्ञाप्य गुरोन् विभुः निर्गमय्यावरोधान् स्वान् ससुतान् सपरिच्छदान् सङ्कर्षणमनुज्ञाप्य यदुराजञ्च शत्रुहन् सूतोपनीतं स्वरथमारुहद्गरुडध्वजम् ततो रथद्विपभटसादिनायकैः करालया परिवृत आत्मसेनया मृदङ्गभेर्यानकशङ्खगोमुखैः प्रघोषघोषितककुभो निराक्रमत् नृवाजिकाञ्चन शिबिकाभिरच्युतं सहात्मजाः पतिमनुसुव्रताययुः वराम्बराभरणविलेपनस्रजः सुसंवृता नृभिरसि चर्मपाणिभिः नरोष्ट्रगोमहिषखराश्वतर्यनः करेणुभिः परिजनवारयोषितः स्वलङ्कृताः कटकुटिकम्बलाम्बराद्युपस्कराययुरधियुज्य सर्वतः बलं बृहध्वजपटछत्रचामरैर्वरायुधाभरणकिरीटवर्मभिः दिवांशुभिस्तुमुलरवं बभौरवेर्यथार्णवः क्षुभिततिमिङ्गिलोर्मिभिः अथो मुनिर्यदुपतिना सभाजितः प्रणम्य तं हृदि विदधद्विहायसा निशम्य तद्व्यवसितमाहृतार्हणो मुकुन्दसन्दर्शननिर्वृतेन्द्रियः राजदूतमुवाचेदं भगवान् प्रीणयन् गिरा मा भैष्टदूतभद्रं वो घातयिष्यामि मागधम् इत्युक्तः प्रस्थितो दूतो यथावदवदन् नृपान् तेऽपि सन्दर्शनं शौरेः प्रत्यैक्षन्यन्मुमुक्षवः आनर्तसौवीरमरोंस्तीर्त्वा विनशनं हरिः गिरीन्नदीरतीयाय पुरग्रामव्रजाकरान् ततो दृषद्वतीं तीर्त्वा मुकुन्दोऽथ सरस्वतीं पञ्चालानथ मत्स्यांश्च शक्रप्रस्थमथागमत् तमुपागतमाकर्ण्य प्रीतो दुर्दर्शनं नृणाम् अजातशत्रुर्निरगात् सोपाध्यायः सुहृद्वृतः गीतवादित्रघोषेण ब्रह्मघोषेण भूयसा अभ्ययात् स हृषीकेशं प्राणाः प्राणमिवादृतः दृष्ट्वा विक्लिन्नहृदयः कृष्णं स्नेहेन पाण्डवः चिरादृष्टं प्रियतमं सस्वजेथ पुनः पुनः
दोर्भ्यां परिष्वज्य रमामलालयं मुकुन्दगात्रं नृपतिर्हताशुभः लेभे परान्निर्वृतिमश्रुलोचनो हृष्यत्तनुर्विस्मृतलोकविभ्रमः तं मातुलेजं परिरभ्य निर्वृतो भीमस्मयन् प्रेमजवाकुलेन्द्रियः यमो किरीटी च सुहृत्तमं मुदा प्रवृद्धबाष्पाः परिरेभिरेच्युतम् अर्जुनेन परिष्वक्तो यमाभ्यामभिवादितः ब्राह्मणेभ्यो नमस्कृत्य वृद्धेभ्यश्च यथार्हतः मानितो मानयामास कुरुसृञ्जयकैकयान् सूतमागधगन्धर्वा वन्दिनश्चोपमन्त्रिणः मृदङ्गशङ्खपटः वीणापणवगोमुखैः ब्राह्मणाश्चारविन्दाक्षं तुष्टुवुर्ननृतुर्जगुः एवं सुहृद्भिः पर्यस्तः पुण्यश्लोकशिखामणिः संस्तूयमानो भगवान् बिभेशालङ्कृतं पुरम् संसिक्तवर्त्मकरिणां मदगन्धतोजैश्चित्रध्वजैः कनकतोरणपूर्णकुम्भैः मृष्टात्मभिर्नवदुकूलविभूषणस्रग्गन्धैर्नृभिर्युवतिभिश्च विराजमानम् उद्दीप्तदीपबलिभिः प्रतिसद्मजालनिर्यातधूपरुचिरं विलसत्पताकम् मूर्धन्यहेमकलशैरजतोरुशृङ्गैर्जुष्टं ददर्श भवनेः कुरु राजधामा प्राप्तं निशम्य नरलोचनपानपात्रमौत्सुक्य विश्लथितकेशदुकूलबन्धाः सद्यो विसृज्य गृहकर्मपतींश्च तल्पे द्रष्टुं ययुर्युवतयः स्म नरेन्द्रमार्गे तस्मिन् सुसङ्कुल इभाश्वरथद्विपद्भिः कृष्णं सभार्यमुपलभ्य गृहाधिरूढाः नार्यो विकीर्य कुसुमैर्मनसोपगुह्य सुस्वागतं विदधुरुत्स्मय वीक्षितेन ऊचुस्त्रियः पथि निरीक्ष्य मुकुन्दपत्नीस्तारायथोडुपसहाः किमकार्यमूभिः यच्चक्षुषां पुरुषमौलिरुदारः सलीलावलोककलयोत्सवमातनोति तत्र तत्रोपसङ्गम्य पौरामङ्गलपाणयः चक्रुः सपर्यां कृष्णाय श्रेणीमुख्याः तैः सह अन्तःपुरजनैः प्रीत्या मुकुन्दः फुल्ललोचनैः ससम्भ्रमैरभ्युपेतः प्राविशद्राजमन्दिरम् पृथा विलोक्य भ्रात्रेयं कृष्णं त्रिभुवनेश्वरम् प्रीतात्मोत्थाय पर्यङ्कात् सस्नुषा परिषस्वजे गोविन्दं गृहमानीय देवदेवेशमादृतः पूजायान्नाविदत्कृत्यं प्रमोदोपहतो नृपः पितृष्वसुर्गुरुस्त्रीणां कृष्णश्चक्रेऽभिवादनम् स्वयं च कृष्णया राजन् भगिन्या चाभिवन्दितः श्वश्वासञ्चोदिता कृष्णा कृष्णपत्नीश्च सर्वशः आनर्च रुक्मिणीं सत्यां भद्रां जाम्बवतीं तथा कालिन्दीं मित्रविन्दां च शैब्यां नाग्नजितीं सतीम् अन्याश्चाभ्यागतायास्तु वासस्रङ्मण्डनादिभिः सुखं निवासयामास धर्मराजो जनार्दनम् ससैन्यं सानुगामात्यं सभार्यं च नवन्नवम् तर्पयित्वा खाण्डवेन बह्निं फाल्गुनसंयुतः मोचयित्वा मयञ्जेन राज्ञे दिव्या सभा कृता उवास कतिचिन्मासान् राज्ञः प्रियचिकीर्षया विहरन् रथमारुह्य फाल्गुनेन भटैर्वृतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णस्येन्द्रप्रस्थागमनं नामैकसप्ततितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।